ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। क्षेत्र क्षेत्रज्ञ विभाग योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतत् यो वेति तं प्रागुः क्षेत्रज्ञ इति तत्विदः। क्षेत्रज्ञञ्चाभिमाविद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यज्ञानं मदं मम। तच्चेत्रयच्च यादृक् च यद्विकारि यदश्च यत् स च यो प्रभावश्च तत्सामसेन समासेन मे शृणु। ऋषिभिः बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः। एतच्चेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। इन्द्रियादेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषनुदर्शनम्। असक्तिरनभिष्वङ्गः पुत्रधारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी चारिणी विविक्तदेशसेवित्वम् अरदिर्जनसंशति। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्तम् अज्ञानै यथोन्यथा। ज्ञेयै यत्तत् प्रवक्ष्यामि यज्ञात्वं मृदमश्नुते। अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। सर्वतः पाणिपादं तद् सर्वदोषिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् असरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं कृष्णुप्रभविष्णु च ज्योतिषामवितज्ज्योतिः तमसः परमुच्यते। ज्ञानज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्। इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासदः। मद्भक्त एतत् विज्ञाय मद्भावयोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनादिवुभावपि
विकारांश्च गुणं विकारांश्च गुणांश्चैव विद्धि प्रकृति संभवान् कार्यकारण कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु उपद्रष्टानुमन्दाच्च भर्ता भोक्ता महेश्वरः परमात्मेति चोप्युक्तः देहेऽस्मिन् पुरुषः परः ययो वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मनाम् अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्येत्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चादितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञ संयोगात् तद्विद्धि परदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्यात्मनात्मानं ततो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथक् भावम् एकस्तमनुष्यति तद एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वगतं शौष्ण्यात् आकाशन्नोपलिप्यते सर्वत्र वस्थितो देहे तदात्मानोपलिप्यते यथा प्रकाश्यत् एकः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्रि तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् चक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्यायः। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानन्यानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमिदो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च मम योनिर्महत् ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय
मूर्तयः सम्भवन्ति याः तासां ब्रह्म महत् योनिः अहं बीजः प्रदः पिता पिता सत्त्वं रमस्तम इति गुणाः प्रकृतिसम्भवाः निपत्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वन्निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्घेन पत्नादि ज्ञानसङ्घेन चानघ रजोरागात्मगौ वित्ति तृष्णासङ्गसमुद्भवम् तन्निबध्नादि कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजौ वित्ति मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नादि भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रमस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यथा तथा विद्यात् विवृद्धं सत्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते प्रवृद्धे कुरु नन्दन यदा यदा सत्त्वे प्रवृद्धे तु प्रलययादि देहपृथक् तदोत्तमविधान् लोकान् अमलान् प्रतिपत्स्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्यागुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् सञ्जायते ज्ञानं रजसो लोप एव च प्रमादमोहौ तमसः भवदो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्तथाः अथो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परो वेत्ति मद्भावं शोधि गच्छति गुणानेदानदीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अधीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणान् नदिवर्तते श्रीभगवान् उवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनक गुणैर्यो न निविशाल्यते गुणावदन्त इत्येव यो वदिष्ठति नेङ्कते समदुःखसुखैः स्वस्थः समलोष्टाश्मकाञ्चनः
तुल्य प्रिया प्रियो धीरः तुल्य निन्दात्म संस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिभक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समद्धीत्यैधान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखैश्चैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः ओम श्री परमात्मने नमः अथ पंचदशोऽध्यायः पुरुषोत्तम योगः श्री भगवानुवाच ऊर्ध्वमूलमदशाखम् अश्वत्थं प्रागुरव्ययम् छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृत्ता विषयप्रवालाः अधश्य मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येक तथोपलभ्यते नान्तो न चादिर्न च सम्प्रदिष्टा अश्वत्थमेनं सुविरूढमूलम् अशङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चात्यं पुरुषं प्रबध्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजिदशङ्कदोषाः अध्यात्मनित्या विनिवृत्तकामाः त्वन्त्वयि विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढः पदमव्ययं तत् न तत्पाशते सूर्यग न शशङ्को न पावकः यत्कत्वा न निवर्तन्ते तत्ताम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरै यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि शय्यादि वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितिवापि भुञ्जानौ वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति चक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यकदन्तेजः जगद्भाष्यतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् कामाविश्य च भूतानि धारयाम्यहमोचसा उष्णामि
पश्यति सर्वाहं सोमो भूत्वा रसात्मकः मगः अकौ वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिज्ञानमभोगनं च वेदैश्च सर्वैरगमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके चरश्चाक्षर एव च क्षरः सर्वाणि भूतानि गूढस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात् यस्माक्षरमतीतोऽहम् अक्षरादभिचोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो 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 मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।